श्रीलक्ष्मीनारायण कवचम् श्रीभैरवोवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामह ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो राजसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादेश्य किं वक्षे हमतः परां कवचाशस्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मीनारायण कवचस्य शिव ऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। ध्यानं पूर्णेन्दुवदनं पीत वशनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ओं वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः अंग आंग इंग इंग पातु वक्षो ओम लक्ष्मी त्रिपुरेश्वरः ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजा ह्रीं ह्रीं ऐं ऐं पादपृष्ठं हसौः लक्ष्मी नृसिंहका ओम औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्णुरस्रवः कं खं गं घं गुदं पातु ह्रीं लक्ष्मी कैडभान्तकः चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरप्रभुः टां ठं डं ढं कडिं पातु नारायणाय नायकः तां थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ओं ह्रीं लक्ष्मी चतुर्भुजः यं ब्रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधर सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं सः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्ग पाशयष्टे ध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्धे ब्रह्मावतास्यमां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले दूते
विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाश्यमां केशवः। ह्रीं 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 हः हसौ हस हसौ वह्निर्वातन्माधव। ह्रीं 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 जलपर्वताग्निभयतः पायादन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इदीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां। 10 वारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलक्षेद्रौ भुजे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकामूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपून् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृद्वत्सा च याङ्गना सा वन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं धात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन न सिद्धि शान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सयोनिवत्। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर दमोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुंठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शंखचक्र गदा पद्मधर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिः पापहर्ता विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वाशवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी
चंद्रमास्तारकेश्वरः वायुष्य बलवान् लोके वरुणो राजसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादेश्य किं वक्षे हमतः परां कवचाशस्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। ध्यानं पूर्णेन्दुवदनं पीत वशनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मी नारायणं भजे। ओम वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रे वता लक्ष्मी गोविंदो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नंदेकनंदनः अंग आंग इंग इंग पातु वक्षो ओम लक्ष्मी त्रिपुरेश्वरः ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुड़ध्वज ह्रीं ह्रीं ऐं ऐं पाद पृष्ठं हसौः लक्ष्मी नृसिंहक ओम ओम अंग अह पातु नाभिं ह्रीं लक्ष्मी विष्णुस्रवः कं खं गं घं गुदं पातु ह्रीं लक्ष्मी कैडभान्तकः चं छं झं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभुः टां ठां डं ढं कडिं पातु नारायणाय नायकः तां थां दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ओम ह्रीं लक्ष्मी चतुर्भुजः यं ब्रां लं वं पातु जंघे हसौ लक्ष्मी गदाधर सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथांगभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनो सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्ग पाशयष्टे ध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वधो नित्य मूर्धे ब्रह्मावताश्यमां दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणः सर्वतः रणे राजकुले दूते विवादे शत्रुसंकटे ओम ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु ओम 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 रणराजचौरिरिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वह्निर्वातन्माधव ह्रीं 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 जलपर्वताग्ने भयतः पायादन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं
चतुर्वर्गफलप्रदां सर्वसौभाग्यनिलयं सर्वसारसदप्रदां लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्येत् लक्ष्मी नारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचं मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलक्षेद्रौ भुजे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकामूर्धनि लक्ष्मी नारायणं स्मरन् रणे रिपून् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृद्वत्सा च याङ्गना सा वन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं धात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन न सिद्धि शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मी नारायण प्रियं वज्रपंजरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मी नारायण स्तोत्रम् श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविंद भक्तकाम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर दमोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुड़ध्वज वैकुंठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शंखचक्र गदा पद्मधर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिः पापहर्ता विज्ञापितं ते तदशेष साक्षिन् मामुद्धरार्तं पतितं तवाग्रे अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामह ईश्वरोऽहं शिवो भीमो वाशवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो राजसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान् रावणादेश्य किं वक्षे हमतः परां कवचाशस्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः
ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः ध्यानं पूर्णेन्दुवदनं पीत वशनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मी नारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं शशिरूरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वज ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौः लक्ष्मी नृसिंहक ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्णुरस्रवः कं खं गं घं गुदं पातु ह्रीं लक्ष्मी कैडभान्तकः चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वर प्रभुः टां ठं डं ढं कडिं पातु नारायणाय नायकः तां थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधर सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्ग पाशयष्टे ध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्धे ब्रह्मावतास्यमां दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले दूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मी नारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वह्निर्वातन्माधव ह्रीं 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 जलपर्वताग्ने भयतः पायादन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं
लभेत् मोक्षं स साधकः गन्धाष्टकेन विलक्षेद्रौ भुजे जपन्मनुं पीतसूत्रेण संवेष्ट सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकामूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपून् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृद्वत्सा च याङ्गना सा वन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं धात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन न सिद्धि शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायण प्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायण स्तोत्रम् श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविंद भक्तकाम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर दमोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुड़ध्वज वैकुंठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शंखचक्र गदा पद्मधर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिः पापहर्ता विज्ञापितं ते तदशेष साक्षिन् मामुद्धरार्तं पतितं तवाग्रे अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामह ईश्वरोऽहं शिवो भीमो वाशवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो राजसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादेश्य किं वक्षेऽहमतः परां कवचाशस्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मीनारायण कवचस्य शिव ऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। ध्यानं पूर्णेन्दुवदनं पीत वशनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ओम वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः
हसो नेत्रेवता लक्ष्मी गोविंदो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठां सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नंदेकनंदनः आंग आंग इंग इंग पातु वक्षो ओम लक्ष्मी त्रिपुरेश्वरः ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुड़ध्वजा ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौः लक्ष्मी नृसिंहका ओम ओम अंग अह पातु नाभिं ह्रीं लक्ष्मी विष्णुस्रवः कां खां गां घां गुदं पातु ह्रीं लक्ष्मी कैडभान्तकः चां छां जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वर प्रभुः टां ठां डं ढं कडिं पातु नारायणाय नायकः तां थां दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पां फं बं भं पातु जानु ओम ह्रीं लक्ष्मी चतुर्भुजः यं ब्रां लं वं पातु जंघे हसौ लक्ष्मी गदाधर सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथांगभृत् लं सः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इंद्रो मां पूर्वतः पातु वह्निर्वहनो सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्ग पाशयष्टे ध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्धे ब्रह्मावताश्यमां दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्याद त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसंकटे ओम ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु ओम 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 रणराजचौररिपुतः पायास्य मां केशवः ह्रीं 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 हः हसौ हस हसौ वह्निर्वातन्माधव ह्रीं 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 जलपर्वताग्ने भयतः पायादन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारसदप्रदं लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवोकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचं मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलक्षेद्रौ भुजे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकामूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपून् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृद्वत्सा च याङ्गना सा वन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं धात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी
कवचास्य पार्वती विनानेन न सिद्धि शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मी नारायण प्रियं वज्रपंजरकं वर्म गोपनीयं सयोनिवत् श्रीलक्ष्मी नारायण स्तोत्रम् श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविंद भक्तकाम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर दमोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुड़ध्वज वैकुंठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शंख चक्र गदा पद्मधर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं ते तदशेष साक्षिं मामुद्धरार्तं पतितं तवाग्रे अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामह ईश्वरोऽहं शिवो भीमो वाशवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो आदिशाम्पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादेश्य किं वक्ष्येऽहमतः परां कवचाशस्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। ध्यानं पूर्णेन्दुवदनं पीत वशनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मी नारायणं भजे। ओम वासुदेवो वतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रे वता लक्ष्मी गोविंदो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नंदैकनंदनः अंग आंग इंग इंग पातु वक्षो ओम लक्ष्मी त्रिपुरेश्वरः ओम ओम ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुड़ध्वज
ल्रीं ल्रीं ऐं ऐं पादपृष्ठं हसौः लक्ष्मी नृसिंहक। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्णुरस्रवः। कं खं गं घं गुदं पातु ह्रीं लक्ष्मी कैडभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरप्रभुः। टां ठां डं ढं कडिं पातु नारायणाय नायकः। तां थां दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधर। सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं यं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ईशान्यामीशरोवतु। वज्रशक्ति दण्डखड्ग पाशयष्टे ध्वजाङ्किताः। शशूला सर्वदा पान्तु दिगीषा परमार्थदा। अनन्तः पात्वधो नित्य मूर्धे ब्रह्मावतास्य मां। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादो नरसिंहकः। संकर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मी नारायणो वतु। ॐ ॐ ॐ रणराजचौररिपुतः पायास्य मां केशवः। ह्रीं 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 हः हसौ हस हसौ वह्निर्वातन्माधव। ह्रीं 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 जलपर्वताग्ने भयतः पायादन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इदीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं। लक्ष्मी संवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यां यः पठे नित्यं कवचं मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलक्षेद्रौ भुजे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकामूर्धनि लक्ष्मीनारायणं स्मरन्। रणे रिपून् विजित्याशु कल्याणे गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृद्वत्सा च याङ्गना सा वन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं धात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन न सिद्धि शान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ
श्रीहरिभक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर दमोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुंठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शंखचक्र गदा पद्मधर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिः पापहर्ता विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे